नमस्कारः। भवतां समेषां स्वागतम् अस्ति। इदानीं वयं पञ्चमपाठं पठिष्यामः। इतः पूर्वं चतुर्थपाठे भूमिसूक्तस्य आदितः पञ्चमन्त्रा व्याख्याता भवद्भिः अवगताश्च। भवन्तः जानन्ति यत् भूमिसूक्तस्य 10 मन्त्राः अस्माभिः पठनीयाः सन्ति। अतः ये अवशिष्टाः पञ्चमन्त्राः सन्ति तेषां व्याख्यानम् अत्र भविष्यति। किञ्च पूर्वस्मिन् पाठे येषां मन्त्राणां व्याख्यानं जातं तत्र भवद्भिः स्मृतं स्यादेव। यतोहि के गुणाः पृथिवीं धारयन्ति, पृथिवी च नानाविधानि औषधानि बिभर्ति। अस्माकं जीवनस्य यत् किञ्चित् साधनं वर्तते तत् सकलमपि भूमिः पुष्णाति। सा भूमिः अस्माकं कृते धनादिकं प्रददातु इत्यादिकं सर्वं वर्णितं वर्तते पूर्वोक्तेषु मन्त्रेषु। इदानीं षष्ठमन्त्रतः आरभ्य 10ममन्त्रं यावत् पञ्चानां मन्त्राणां व्याख्यानं प्रस्तूयते। तत्र भूमिसूक्तस्य षष्ठः मन्त्रो वर्तते विश्वम्भरा वसुधानि प्रतिष्ठा हिरण्यवक्षा जगतो निवेशनी वैश्वानरं बिभ्रति भूमिरग्नि मिन्द्रवृषभा द्रविडेनो दधातु। इदानीम् अस्य मन्त्रस्य परिचयं प्राप्नुमः। अस्य मन्त्रस्य अथर्वा ऋषिः वर्तते। अस्मिन् मन्त्रे त्रिवसाना षट्पदा जगति छन्दो वर्तते। अस्य मन्त्रस्य भूमिः देवता च वर्तते इति बोध्यम्। सन्दर्भः: अस्मिन् मन्त्रे पृथिव्याः नैकविधं वैशिष्ट्यं वर्णयित्वा ततः धनं कामितं वर्तते। यतोहि भवन्तः जानन्ति एव अस्माकम् इदानीं धनस्यापि आवश्यकता वर्तते। तावत् अस्य मन्त्रस्य अन्वयं पश्यामः। विश्वम्भरा वसुधानि प्रतिष्ठा हिरण्यवक्षा जगतः निवेशनी वैश्वानरम् अग्निम् इन्द्रऋषभा बिभ्रती भूमिः नः द्रविणे दधातु इति। अस्मिन् मन्त्रे यानि पदानि समागतानि सन्ति तेषाम् अर्थं विचारयामः। विश्वम्भरा। विश्वम्भरा शब्दस्य अर्थः भवति विश्वम् अर्थात सर्वं बिभर्ति इति विश्वम्भरा। अर्थात सर्वेषामपि भरणकर्त्री या वर्तते सा विश्वम्भरा भवति। वसुधानि। वसूनि धनानि ऐश्वर्यादीनि वा धीयन्ते स्थाप्यन्ते पोष्यन्ते च अस्याम् अनया वा इति वसुधानि। अर्थात धनादिनिधिरूपा प्रतिष्ठा। प्रतिष्ठा शब्दस्य अत्र अर्थः वर्तते प्रकर्षेण सर्वं तिष्ठति यस्यां या प्रतिष्ठा। अर्थात सर्वमपि यस्यां तिष्ठति विराजते सा प्रतिष्ठा सर्ववस्तूनाम् आधारभूता। हिरण्यवक्षाः। हिरण्यं स्वर्ण रजत माणिक्य वज्र मौक्तिक्य वैडूर्य प्रवाल नीलकादिरत्नं वक्षसि हृदये यस्याः सा हिरण्यवक्षाः। अर्थात समस्त रत्नधात्री। जगतः अर्थात संसारस्य निवेशनी अर्थात निवास हेतुभूता निवासकारयित्री वा। वैश्वानरं। विश्वेषां नराणां समूहं तद्घटितं राष्ट्रं प्राणाग्निं जठराग्निं वा अग्निम् अर्थात अग्निनामकं देवं बाह्याग्निम् अग्रनयनकर्तारं जनसमवायनायकं वा। इंद्रऋषभा अर्थात इंद्रऋषभौ अर्थात ऐश्वर्यसम्पन्नः शत्रुसंहारको देवविशेषः तत्सदृशः स्वामी वीरो राजा वा इंद्रः। ऋषभश्च वृषभः धनाद्यभिलषित
मनोरथ वर्षण कर्ता ज्ञानी वा। तथा च इंद्रस्य ऋषभश्च इंद्र ऋषभौ तौ च बिभ्रति अर्थात धारयन्ति पोषयन्ति च भूमिः अर्थात अस्माकं मातृभूमिः नः अर्थात अस्मभ्यम अस्माकं कृते वा द्रविणे अर्थात धनं दधातु धारयतु प्रददातु वा। अथवा नः अर्थात अस्मान् सर्वान् अपि जनान् द्रविणे धने दधातु अर्थात स्थापयतु। तदनुसारम् अस्य मंत्रस्य अयम् अर्थः संपद्यते यत् विश्वभरणकर्त्री रत्ननिधिरूपा वसुधानी वसुधारयित्री सर्ववस्त्वाधाररूपा हिरण्यादिगर्भा जगतः स्वस्यां निवेशकर्त्री वैश्वानरम् अग्निम् इंद्रऋषभौ च बिभ्रति अथवा नरसमूहं तदग्रगामिनेतारं शत्रुसंहारकैश्वर्ययुक्त शूररूपम् इंद्रं ज्ञानरूपादिकं सकलाभिलषितवस्तु वर्षणशीलं वा ऋषभं च बिभ्रति अर्थात तद्धारणपोषणादिकं च कुर्वती भूमिः अस्मभ्यं द्रविणं दधातु इति मंत्रार्थः। अस्य मंत्रस्य अयं भावो वर्तते यत् या भूमिः विश्वंभरा रत्ननिधिः हिरण्यगर्भा सर्वाधारभूता जगतो निवेशनी च वर्तते या भूमिः रत्नधारणकर्तारम् अग्निम् ऐश्वर्यशालिनम् इंद्रम् अभीष्टवर्षकं ऋषभं चापि बिभ्रती वर्तते सा प्रार्थिता सेविता वा सती अस्मभ्यं तु नूनमेव द्रविणं प्रदास्यति इति तात्पर्येण द्रविणकामना कृता वर्तते। अर्थात भूमिः अस्मभ्यं शूरेभ्यो ज्ञानिभ्यो नेतृभ्यो नरनिकरेभ्यश्च धनादिकं प्रददातु इति भावः। अस्य सूक्तस्य सप्तमो मंत्रः भवति यां रक्षन्त्यस्वप्ना विश्वदानीं देवा भूमिं पृथिवीमप्रमादं यां रक्षन्त्यस्वप्ना विश्वदानीं देवा भूमिं पृथिवीमप्रमादं सा नो मधु प्रियं दुहामथो उक्षतु वर्चसा। अस्य मंत्रस्य परिचयं प्राप्नुमः। अस्य मंत्रस्य अथर्वा ऋषिः प्रस्तारपङ्क्तिः छन्दो भूमिर्देवता च वर्तते इति बोध्यम्। प्रसङ्गः अस्मिन् मन्त्रे देवैः रक्षितायाः भूमेः वैशिष्ट्यं प्रतिपाद्य ततश्च वर्चसा परिपूर्णता कामिता वर्तते। इदानीं तावत् अस्य मन्त्रस्य अन्वयं पश्यामः वयम्। अस्वप्नाः देवाः यां विश्वदानीं पृथिवीं भूमिम् अप्रमादं रक्षन्ति अथो दुहां मधुप्रियं च सा वर्चसा नः उक्षतु। अस्मिन् मंत्रे यानि पदानि प्रयुक्तानि सन्ति तेषाम् अर्थः विचार्यते। अस्वप्नाः अर्थात न विद्यते स्वप्नः येषु ते अस्वप्नाः अर्थात निद्रा तंद्रा अज्ञान आलस्यादि दुर्गुणगणरहिताः देवाः अर्थात सुरगणाः विबुधवीरादयो दिव्यपुरुषा वा यां विश्वदानीं विश्वं सर्वं वा ददाति इति विश्वदानी सकलपदार्थदात्री तां विश्वदानीं पृथिवीं प्रथितां विस्तृतां विशालां वा भूमिं मातृभूमिं धरित्रीं अप्रमादं प्रमादाभावेन अर्थात प्रमादरहिताः सदा सावधानाः च सन्तो रक्षन्ति एतद् रक्षणपालनादिकं कुर्वन्ति। अथो अर्थात अपि च या भूमिः दुहां मधुप्रियम् अर्थात दुहने सति मधुरं प्रियम् अर्थात सर्वहितकरं पदार्थं ददाति सा भूमिः
वर्चसा अर्थात शौर्य ज्ञानैश्वर्यादिना नः अस्मान् उक्षतु अर्थात परिपूर्णान् करोतु इति। अत्र पृथ्वी शब्दः अपि प्रयुक्तः वर्तते, भूमि शब्दः अपि प्रयुक्तः वर्तते। अतः पुनरुक्तेः आशंका न करणीया, यतोहि अस्मिन् मन्त्रे पृथ्वी शब्दस्य अर्थः विस्तृता इति। तथा च अस्य मन्त्रस्य अर्थो भवति निद्रादिरहिताः देवाः दिव्यपुरुषा वा सावधानतया यां सर्वस्वदायिनीं प्रथितां भूमिं रक्षन्ति। या च भूमिः दोहने सति मधुरं प्रियं सकलं हितकरञ्च वस्तु ददाति, सा भूमिः वर्चसा अर्थात तेजो वीरता ज्ञानैश्वर्यादिना अस्मान् सर्वानपि जनान् परिपूर्णान् करोतु। भवन्तः पश्यन्तु, अत्र अप्रमादम् इति पदं प्रयुक्तं वर्तते, अस्वप्नाः इति पदं प्रयुक्तं वर्तते। अस्वप्नः इत्यस्य अभिप्रायः सर्वेपि देवाः दिव्यपुरुषाः वा स्वप्नादिरहिताः सर्वदा जागरिताः सन्तः, अथ च जागरिताः सन्तोपि कदाचित् न अपितु अप्रमादं प्रमादराहित्येन सर्वदा भूमिं रक्षन्ति इति भावः बोध्यः। अस्तु, अस्य मन्त्रस्य अयं भावो वर्तते यत् आलस्य अज्ञान निद्रा तन्द्रादिविहीनैः देवैः सदा अवधानेन रक्षिता सर्वस्वदानरता कामधेनुवद् निखिलमनोरथप्रदात्री च भूमिः शौर्याद्युत्तमगुणैः उत्तमभोगैश्च अस्मान् सर्वानपि परिपूरयतु इति। अतः परम् अस्य सूक्तस्य अष्टमो मन्त्रः वर्तते यार्णवेधि सलिलमग्र आसीद् यां मायाभिरन्वचरन् मनीषिणः यस्या हृदयं परमे व्योमन् सत्येनावृतममृतं पृथिव्याः सा नो भूमिस्त्विषिं बलं राष्ट्रे दधातु तमे। अस्य मन्त्रस्य परिचयं प्राप्नुमः। अस्य मन्त्रस्य ऋषिः अथर्वा वर्तते। अस्मिन् मन्त्रे षट्पदा विराडष्टिः छन्दो छन्दः प्रयुक्तं वर्तते। अस्य मन्त्रस्य भूमिः देवता च वर्तते। प्रसङ्गः: या पृथ्वी पूर्वं जले निमग्ना आसीत्, या मनीषिभिः सेविता वर्तते, यस्याः हृदयम् अमृतम् इव सत्येन आवृतं वर्तते, या परमव्योम्नि स्थिता च वर्तते, सा भूमिः अस्माकम् उत्तमराष्ट्रे दिव्यप्रकाशं बलञ्च दधातु इति कामना अस्मिन् मन्त्रे कृता वर्तते। अस्य मन्त्रस्य अन्वयः एवं बोध्यः: या अग्रे अर्णवे अधिसलिलम् आसीत्, मनीषिणः मायाभिः याम् अन्वचरन्, परमे व्योमन् यस्याः पृथिव्याः हृदयम् अमृतं सत्येन आवृतं, सा भूमिः नः उत्तमे राष्ट्रे त्विषिं बलं दधातु इति। अस्मिन् मन्त्रे प्रयुक्तानां पदानाम् एवम् अर्थः बोध्यः: या अर्थात् या पृथिवी, अग्रे अर्थात् पूर्वकाले, अर्णवे अर्थात् समुद्रे, अधिसलिलम् अर्थात् सलिले जले वा निमग्ना आसीत्, मनीषिणः अर्थात् मनसः ईशिणः मननशीला विद्वांसो वा, मायाभिः अर्थात् स्वस्वकर्मदक्षताभिः अन्वचरन् सेवनम् अनुगमनं वा अकुर्वन्, या पृथिवी परमे व्योमन् अर्थात् महति आकाशे स्थिता वर्तते, यस्याः पृथिव्याः
हृदयम अर्थात अंतर्भागम, अमृतम अर्थात अमृतमेव सुधेव, सत्येन सत्यसंकल्पेन सत्यबलेन सत्यस्वरूपेण वा आवृतम अर्थात व्याप्तम आच्छादितम वा वर्तते, सा अर्थात तादृशी, भूमि अर्थात पृथ्वी, नः अर्थात अस्माकं, उत्तमे श्रेष्ठे, राष्ट्रे देशे भूभागे वा, तुषिम अर्थात तेजो दिव्य प्रकाशम, बलम शारीरिक बल शूरतादिकंच दधातु धारयतु ददातु वा इति। अस्य मंत्रस्य अयम् अर्थो भवति यत् या पृथिवी पूर्वं सागरे जले निमग्ना आसीत्, मनीषिणो यस्याः पृथिव्याः स्वस्वकर्मकौशलादिना सेवाम् अकुर्वन् या महत्तमे आकाशे स्थिता वर्तते, यस्याः पृथिव्याः हृदयम् अमृतमिव सत्येन व्याप्तं वर्तते, तादृशी सा भूमिः अस्माकम् अस्मिन् श्रेष्ठे राष्ट्रे दिव्यं तेजो बलादिकञ्च दधातु इति। अस्य मन्त्रस्य अयं भावो विद्यते यत् एषा जलात् उद्धृता मनीषिगणसेविता महाकाशे समवस्थिता सत्येन व्याप्तहृदया च पृथिवी अस्माकं राष्ट्रे समाजे च दिव्यं प्रकाशं सद्बलादिकं च प्रददातु इति। अतः परम् अस्य सूक्तस्य नवमो मन्त्रः एवं बोध्यः, यस्यामापः परिचराः समानीरहोरात्रे अप्रमादं क्षरन्ति, सा नो भूमिर्भूरिधारा पयो दुहामथो उक्षतु वर्चसा। अस्य मन्त्रस्य परिचयं प्राप्नुमः। पूर्ववत् अस्य मन्त्रस्य अथर्वा ऋषिः परानुष्टुप् छन्दः भूमिर्देवता च वर्तते इति ज्ञातव्यम्। प्रसङ्गः, यस्यां भूमौ आपः इव जलानि इव परिव्राजकाः समदृष्टयः सन्तो विचरन्ति, अथवा समदृष्टयः परिचराः आपः क्षरन्ति, सा भूमिः खाद्य पेयादिवस्तुना तेजसा च अस्मान् वर्धयतु इति कामना अस्मिन् मन्त्रे कृता वर्तते। अस्य मन्त्रस्य अन्वयः एवं बोध्यः, यस्यां परिचराः समानीः आपः अहोरात्रे अप्रमादं क्षरन्ति, अथो भूरिधारा पयः दुहां, सा भूमिः नः वर्चसा उक्षतु इति। अस्मिन् मन्त्रे समागतानां पदानाम् एवम् अर्थो बोध्यः, यस्याम् अर्थात् यस्यां भूमौ यस्यां पृथिव्यां वा, परिचराः परितः सर्वतो वा चरन्ति भ्रमन्ति इति परिचराः, परिव्राजकाः सेवका वा, समानीः अस्य अर्थः समानदृष्टयः विगतभेदभावा वा, आपः आपः इव अथवा जलरूपाः, अहोरात्रे अर्थात दिवसे रात्रौ च अजस्रम्, अप्रमादं प्रमादराहित्येन क्षरन्ति अर्थात विचरन्ति प्रवहन्ति वा, अथो अर्थात अपि च या भूरिधारा अर्थात नाना प्रकारा नानाविधा वा अथवा नाना प्रकारकं पयः खाद्यपेयादिवस्तु दुहां ददाति, सा भूमिः नः अस्मान् वर्चसा तेजः प्रतापबलादिना उक्षतु अर्थात वर्धयतु परिपूरयतु वा। तदनुसारम् अस्य मन्त्रस्य अर्थः सम्पद्यते, यस्यां भूमौ परिव्राजकाः
तुल्यदृष्टयो भूत्वा अहोरात्रे प्रमादरहिताः सन्तः आपः इव विचरन्ति। अथवा यस्यां भूमौ परिचराः सेवारताः समानदृष्टयश्च आपः अहोरात्रे अप्रमादम् अनवरतं क्षरन्ति प्रवहन्ति। या बहुविधं खाद्य पेयादिवस्तु ददाति सा भूमिः अस्मान् तेजसा बलादिना वा समेधयतु इति। अर्थात अत्र मंत्रस्य अर्थद्वयं कृतं। परिचराः आपः अथवा परिचराः परिव्राजकः इति तद् अर्थद्वयमपि भवता सम्यक् ज्ञातव्यम्। अस्य मन्त्रस्य अयं भावो वर्तते यत् यस्यां भूमौ विगतभेदभावाः भेदभावनारहिताः परिव्राजकाः अर्थात् सन्यासिनः अहर्निशम् अर्थात् अनवरतं परिभ्रमन्ति। यत्र परोपकारभावनया अहोरात्रे आपः प्रवहन्ति सर्वमपि अस्माकं नानाविधं भोज्यपेयादिकञ्च प्रददाति सा भूमिः दिव्यगुणैश्च अस्मान् वर्धयतु। अस्य सूक्तस्य 10मो मन्त्रोऽस्ति यामश्विनावमिमातां विष्णुर्यस्यां विचक्रमे इन्द्रो यां चक्र आत्मनेन मित्रां शचीपतिः सा नो भूमिर्विसृजतां माता पुत्राय मे पयः। अस्य मन्त्रस्य परिचयः एवं बोध्यः। अस्य मन्त्रस्य ऋषिः अथर्वा। अस्मिन् मन्त्रे षट्पदा जगति छन्दः। अस्य भूमिः देवता च इति पूर्वत् अत्र सर्वं बोध्यं। प्रसङ्गः यस्याः भूमेः मापनम् अश्विनौ कृतवन्तौ यस्यां विष्णुः पराक्रमं च कृतवान् इन्द्रो यां शत्रुरहिताम् अकरोत् सा भूमिः अभीष्टं ददातु इति प्रार्थना अस्मिन् मन्त्रे कृता वर्तते। अस्य मन्त्रस्य अन्वयं पश्यन्तु। अश्विनौ याम् अमिमातां विष्णुः यस्यां विचक्रमे शचीपतिः इन्द्रः आत्मने याम् अनमित्रां चक्रे सा नः माता भूमिः मे पुत्राय पयः विसृजताम् इति। अस्मिन् मन्त्रे यानि पदानि समागतानि सन्ति तेषाम् अर्थं विचारयामः। अश्विनौ अर्थात् एतत् नामक देवकुमारौ वर्तेते मने भवन्तः अपि तौ जानन्तः स्युः। तौ अश्विनौ यां भूमिम् अमिमातां मापिताम् अकुरुतां कृतवन्तौ वा। विष्णुः अर्थात् विष्णुनामको व्यापनशीलः पालकश्च देवः यस्यां पृथिव्यां विचक्रमे विविधप्रकारकं पराक्रमं कृतवान्। शचीपतिः अर्थात् शच्याः पतिः शचीपतिः शक्तिपतिर्वा इन्द्रः अर्थात् शत्रुविनाशकः देवः आत्मने स्वस्य कृते यां भूमिम् अनमित्राम् अर्थात् अमित्ररहितां शत्रुशून्यां वा चक्रे अर्थात् कृतवान्। सा अर्थात् पूर्वोक्त गुणविशिष्टा नः अस्माकं माता अर्थात् जननी भूमिः अर्थात् पृथिवी मे अर्थात् मह्यं पुत्राय अर्थात् सुताय पयः अर्थात् दुग्धादि नानाविध भोज्य पेयादि वस्तु विसृजताम् अर्थात् त्यजतु परिकल्पयतु प्रददातु विशेषेण सृजतु वा इति तात्पर्यम्। तदनुसारम् अस्य मन्त्रस्य अर्थो भवति यत् अश्विनौ यां भूमिं परिमापितां कृतवन्तौ यस्यां भूमौ विष्णुः
नानाविधं पराक्रमम् अकरोत्। सचीपतिः इन्द्रश्च आत्मने यां भूमिं शत्रुरहितां कृतवान् सा अस्माकं माता भूमिः मह्यं पुत्राय दुग्धादिभोज्यपेयवस्तु परिकल्पयतु ददातु इति भावः। अस्य मन्त्रस्य अयं भावो बोध्यो यत् अशुभ्यां परिमापिता सचीपतीन्द्रेण शत्रुशून्या कृता विष्णोः नानापराक्रमेण च विशिष्टा अस्माकं जननी पृथिवी अस्मभ्यं पुत्रेभ्यः अपेक्षितम् अभिलषितं च सकलमपि वस्तु ददातु। अर्थात् अपेक्षित वस्तु प्रदानेन अस्मान् सर्वान् अपि जनान् पुत्रवत् पालयतु वर्धयतु इति तात्पर्यम् अस्य। इत्थम् अस्मिन् पाठे पञ्चमन्त्राणां व्याख्यानं जातं। मने भवद्भिः सम्यक् श्रुतं स्यात् अवगतमपि स्यात् इति। अत्रायं सारोबोध्यः यत् विश्वम्भरा रत्नैश्वर्यादिधारिणी देवादिरक्षिता पूर्वोक्तगुणविशिष्टा च एषा पृथिवी अन्नादिसकलापेक्षितवस्तुप्रदानेन पुत्रवत् अस्मान् पालयतु इति निष्कर्षः अत्र बोध्यः। इत्थम् अयं पाठः इदानीं समाप्तिं गतः। भवद्भ्यः सर्वेभ्योऽपि धन्यवादः।